Keep your spine straight. Close your eyes. Take a deep breath in and exhale. Take a deep breath in and exhale. Take a deep breath in. Hold it there. Oh. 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 ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। समस्तजनकल्याणे निरतं करुणामयं नमामि चिन्मयं देवं सद्गुरुं ब्रह्मविद्वरं सद्गुरुं ब्रह्मविद्वरं यो अन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। प्राणान्नमो भगवते पुरुषाय तुभ्यम्। ॐ नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ईश्वरः परमः कृष्णः सच्चिदानन्दविग्रहः अनादिरादिर्गोविन्दः सर्वकारणकारणम् कृष्णं नारायणं वन्दे कृष्णं वन्दे व्रजप्रियम् कृष्णं द्वैपायनं वन्दे कृष्णं वन्दे प्रथासुतम् सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। रमापतिपदाम्भोज परिस्फुरति मानसं सेनापतिमहं वन्दे विश्वक्सेनं निरन्तरम् प्रह्लाद नारद पराशर पुण्डरीक व्यासम्बरीश शुक शौनक भीष्मदाल्भ्यान् रुक्माङ्गदार्जुन वसिष्ठन् विभीषणादीन् पुण्यानिमान् परमभागवतान् स्मरामि। ॐ नमो भगवते वासुदेवाय। जन्माद्यस्य यतोऽन्वयादितरतः चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयः यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकम् सत्यं परं धीमहि। धर्मः प्रोज्झितकैतवोऽत्र परमः निर्मत्सराणां सदा वेद्यं वास्तवमत्र वस्तु शिवदम् तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात्। निगमकल्पतरोर्गलितं फलम् शुकमुखादमृतद्रवसंयुतम् पिबत भागवतं रसमालयम् मुहुरहो रसिका भुवि भावुकाः। यं प्रव्रजन्तमनुपेतमपेतकृत्यम् द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपमतितितीर्षतान्तमोऽन्धम् संसारिणां करुणयाः पुराणगुह्यम्
तं व्याससूनुमुपयामि गुरुं मुनीनां नारायणमस्कृत्य नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये। यस्य भगवताख्या सर्वेषां भक्तिदानृणां स एव करुणा सिन्धुः बोधितात्मा गुरुर्मम। तस्मै श्रीवासुदेवाय धरणीसुररूपिणे गुरुवायुपुरेशाय तुभ्यं श्रीगुरवे नमः। शङ्खचक्रगदा पद्मधारिणे गुरुरूपिणे गुरुवायुपुरेशाय वासुदेवाय ते नमः। संसारसागरे मग्नं दीनं मां करुणानिधे कर्मग्राहगृहीताङ्गं मामुद्धर भवार्णवात्। श्रीमद्भागवताख्योऽयं प्रत्यक्षः कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे। मनोरथो मदीयोऽयं सफलः सर्वथा त्वया निर्विघ्नेनैव कर्तव्यः दासोऽहं तव केशव। शुकरूपप्रबोधज्ञ सर्वशास्त्रविशारद एतत्कथा प्रकाशेन मदज्ञानं विनाशय। पीताम्बरं करविराजितचक्रशङ्खं कौमोदकी सरसिजं करुणासमुद्रम् राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। वातालयेशमनिशं हृदि भावयामि। Pranams to the Lord. Pranams to all the Mahatmas in tonight's Bhagavad session. After 4 months, we are meeting. I know our souls are parched, not hearing the Bhagavad Rasa. So we are still in first canto only. Today we are going to start with chapter 11. So just one quick one-line recap. In the first chapter, Shaunaka and those sages have met in Naimisharanya and they have posed 6 questions. And thus answers to those 6 questions in chapter 2 and chapter 3. Then in chapter 4, we saw how Vedavyasji got frustrated that he's created so many things, but still he was not satisfied. He was figuring out the answer till he gets that he has to do Bhagavad. Then we see in that chapter 5 that how singing Lord's glory is beneficial. And then we heard Naradji's story about what he was, how he was in previous life. And that story continues in chapter 6. Then we get in chapter 7 how Ashwatthama has killed Draupadi's sons and how Arjuna has retaliated. Then we get Kunti giving her pranams to Lord in the most melodious Kunti Stuti in chapter 8. And chapter 9, we see we see how Bhishma is on the verge, on his Sharasan he is. And there, he's going to face Lord.
And we heard in Veena's melodious voice, the Bhishma Stuti. I hope that audio you all have heard many times in past 4 months. In the last chapter, when we saw was the chapter 10, where Krishna is now leaving the Pandavas and he is going to Dwaraka. And in this background, we are entering now chapter 11, where now he's reaching Dwaraka. So what is the welcome and what is it? So we'll go little faster with the intention to complete the chapter. If it doesn't complete, also okay. But when we'll put the sankalpa before starting the chapter, our class, it might help that everybody is on that same page. Okay. Fair enough. So volunteers, raise your hands and we can start off. The number of volunteers I see, accordingly, I'll paste the number of verses. So please raise your hands now and read. How many verses we get? Let's see, 5 raised hands. So we will do 8 per person so that 40 verses can complete. We'll put the intention and start. अथैकादशोऽध्यायः अथैकादशोऽध्यायः सूत उवाच सूत उवाच अनर्तान् स उपव्रज्य वृद्धान् जनपदान् स्वकान् स्वृद्धान् जनपदान् स्वकान् दद्मौ दरवरं तेषाम् विषादं शमयन्निव विषादं शमयन्निव स उच्चकाशे धवलोदरः स उच्चकाशे धवलोदरः करोऽप्युरुक्रमस्याधरशोणशोणिमा दरोऽप्युरुक्रमस्याधरो धरशोणशोणिमा दाध्मायमानः करकञ्जसम्पुटे दाध्यायमानः दाध्मा दाध्मा दाध्मायमानः करकञ्जसम्पुटे यथाब्जखण्डे कलहंस उत्स्वनः Is it Shande or Khande? खण्डे Kha, is it? Ha. Oh. In yours it is Sha? Sha. Yeah, Murdhani Sha. Okay, in mine it is Kha. Okay. Yathabjakhande. I'll change it. Yathabjakhande kalahamsa utsavanaha. Utsavana, no? Utsvanaha. Utsvan. Oh. Yathabjakhande kalahamsa utsvanaha. Correct. Tamupashritya ninadam. Tamupashritya ninadam. Jagat bhaya bhayavaham. Jagat bhaya bhayavaham. Pratyudyayuh prajas sarvaha. Pratyudyayuh prajas sarvaha. Not you. Pratyudyayuh. Oh yeah. Pratyudyayuh prajas sarvaha. Bhartrudarshanalalasaha. Bhartrudarshanalalasaha. Tatropanitabalayah. Tatropanitabalayah. रवेर्दीपमिवादृताः रवेर्दीपमिवादृताः आत्मारामं पूर्णकामम् आत्मारामं पूर्णकामम् निजलाभेन नित्यदा निजलाभेन नित्यदा
प्रीत्युत्फुल्लमुखाः प्रोचुः प्रीत्युत्फुल्लमुखाः प्रोच्युः हर्षगद्गदया गिरा हर्षगद्गदया गिरा पितरं सर्वसुहृदम् पितरं सर्वसुहृदम् अवितारमिवार्भकाः अवितार अवितारमिवार्भकाः. You want me to start from the first all the way? सूत उवाच आनर्तान् स उपव्रज्य स्वृद्धान् जनपदान् स्वकान् दध्मौ दरवरं तेषां विषादं शमयन्निव स उच्चकाशे धवलोदरः दरोऽप्युरुक्रमस्य नो स उच्चकाशे धवलोदरः दरोऽप्यरुक्रमस्याधरशोणशोणिमा दाध्मायमानः करकञ्जसम्पुटे यथाब्जखण्डे कलहंस उत्स्वनः तमुपश्रुत्य निनदं जगदभ्यभयावहम् जगद्भय ओके तमुपश्रुत्य निनदं जगद्भयभयावहम् प्रत्युद्ययुः प्रजाः सर्वाः भर्तृदर्शनलालसाः तत्रोपनीतबलयः रवेर्दीपमिवादृताः आत्मा रामं पूर्णकामं निजलाभेन नित्यदा प्रीत्युत्फुल्लमुखाः प्रीत्युत्फुल्ल प्रीत्युत्फुल्लमुखाः प्रोचुः हर्षगद्गदया गिरा पितरं सर्वसुहृदम् अवितारमिवार्भकाः. I'll pause you, Lataji, and then later, if there are verses balanced, then I'll take you again. Sure. So that the number that we are taking is as per what we get to read. Sure. So over to you, Sajiv ji, for reading the meaning. Suta continued. Reaching his highly prosperous territory of Anartha, Sri Krishna blew his great conch, Panchajanya, to soothe, as it were, the grief of his people caused by his long absence. Being thus blown, the conch, with its white bulb turned red on account of its contact with the rosy lips of the Almighty Lord, shone resplendent in his lotus palms like a loudly singing swan perched on a pair of red lotuses. Hearing that familiar blast, which scared away the terror of the world, the entire population of Dwaraka sallied forth to meet him, longing to see their Lord. They respectfully brought their presents to the Lord, who rejoiced in his own self and was ever perfect in his own inherent bliss, even as one would offer lights to the sun god, the ultimate source of all light. And their countenance beaming with joy, they addressed him, the friend and protector of all, in a voice choked with delight, even as children would speak to their father. It's a beautiful description. The conch turning pink, and then it looks like a swan. Wow, what simile, so richness. That's that bigger shloka, that shloka number 2, that has the description. Beautiful. Suta uvacha anartan sa upavrajya
स्वृद्धान् जनपदान् स्वकान् दद्मौ दरवरन् तेषाम् विषादं शमयन्निव स उच्चकाशे धवलोदरः दरोऽप्युरुक्रमस्याधरशोणशोणिमा दाद्भायमानः करकञ्जसम्पुटे यथाब्जखण्डे कलहंस उत्स्वनः तमुपश्रित्य निनदम् जगद्भयभयावहम् प्रत्युद्ययुः प्रजाः सर्वाः भर्तृदर्शनलालसाः तत्रोपनीतबलयः रवेर्दीपमिवादृताः आत्मारामम् पूर्णकामम् निजलाभेन नित्यदा प्रीत्युत्फुल्लमुखाः प्रोचुः हर्षगद्गदया गिरा पितरं सर्वसुहृदम् अवितारमिवार्भकाः. Beautiful word, Shobhaji. The next set of I will do. न तास्मते नाथ सदाङ्घ्रिपङ्कजम् न तास्मते नाथ सदाङ्घ्रिपङ्कजम् Angra, what? Feet, Pankaja, lotus. So lotus feet. विरिञ्चि वैरिञ्च सुरेन्द्रवन्दितम् विरिञ्च वैरिञ्च सुरेन्द्रवन्दितम् परायणं क्षेममिहेच्छतां परम् परायणं क्षेममिहेच्छतां परम् न यत्र कालः प्रभवेत् परः प्रभुः न यत्र कालः प्रभवेत् परः प्रभुः अवायनस्त्वं भव विश्वभावना भवायनस्त्वं भव विश्वभावना त्वमेव माताथ सुहृत्पतिः पिता त्वमेव माताथ सुहृत्पतिः पिता त्वं सद्गुरुर्नः परमं च दैवतम् त्वं सद्गुरुर्नः परमं च दैवतम् यस्यानुवृत्त्या कृतिनो बभूविम यस्यानुवृत्त्या कृतिनो बभूविम अहो सनाथा भवता स्म यद्वयम् अहो सनाथा भवता स्म यद्वयम् नैविष्टपानामपि दूरदर्शनम् त्रैविष्टपानामपि दूरदर्शनम् प्रेमस्मितस्निग्धनिरीक्षणाननम् प्रेमस्मितस्निग्धनिरीक्षणाननम् पश्येम रूपं तव सर्वसौभगम् पश्येम रूपं तव सर्वसौभगम् यर्ह्यम्बुजाक्षापससार भो भवान् यर्ह्यम्बुजाक्षापससार भो भवान् कुरून्मधून् वाथ सुहृद्विदृक्षया कुरून्मधून् वाथ सुहृद्दिदृक्षया तत्राब्दकोटिप्रतिमः क्षणो भवेत् तत्राब्दकोटिप्रतिमः क्षणो भवेत् रविं विनाक्ष्णोरिव नस्तवाच्युत रविन्विनाक्ष्णोरिव नस्तवाच्युत इति चोदीरिता वाचः इति चोदीरिता वाचः प्रजानां भक्तवत्सलः प्रजानां भक्तवत्सलः शृण्वानोऽनुग्रहं दृष्ट्या शृण्वानोऽनुग्रहं दृष्ट्या तन्वन् प्राविशत् पुरीम्
वितन्वन् प्राविशत् पुरीम् न तास्मतेनाथ सदाङ्घ्रिपङ्कजम् विरिञ्च वैरिञ्च सुरेन्द्रवन्दितम् Virinchano, पराय Virinchi. ओके sorry न तास्मतेनाथ सदाङ्घ्रिपङ्कजम् विरिञ्चि वैरिञ्च्य सुरेन्द्रवन्दितम् परायणं क्षेममिहेच्छतां परम् न यत्र कालः प्रभवेत् परः प्रभुः भवाय नस्त्वं भव विश्वभावन त्वमेव माताथ सुहृत्पतिः पिता त्वं सद्गुरुर्नः परमं च दैवतम् यस्यानुवृत्त्या कृतिनो बभूविम अहो सनाथा भवता स्म यद्वयम् त्रैविष्टपानामपि दूरदर्शनम् प्रेमस्मितस्निग्धनिरीक्षणाननम् पश्येम रूपं तव सर्वसौभगम् यर्ह्यम्बुजाक्षापससार भो भवान् कुरून्मधून् वाथ सुहृद्दिदृक्षया तत्राप्तकोटिप्रतिमः क्षणो भवेत् रविं विनाक्ष्णोरिव नस्तवाच्युत इति चोदीरिता वाचः प्रजानां भक्तवत्सलः शृण्वानोऽनुग्रहन् दृष्ट्या वितन्वन् प्राविशत् पुरीम् Such O a cheap. Lord, we ever bow down before your lotus feet, adored even by Brahma, the creator, Lord Shiva, Brahma's son, and Indra, the ruler of the gods, the supreme resort of those aspiring for the highest. Sorry. You want me to read? Yeah. Can continue. Okay. But you'll continue later or your throat is not I'll just well? take some water. I'll just take some water. Yes, yes. Okay. O Lord, we ever bow down before your lotus feet, adored even by Brahma, Lord Shiva, and Indra, the supreme resort of those aspiring for the highest bliss and beyond the realm of Kala. Be pleased to promote our happiness, O Creator of the universe, for you are our mother and disinterested friend, our Lord and Father. Nay, you are our true preceptor and supreme deity. We have become blessed by serving you. Oh, how fortunate are we in having you as our Lord, since we behold your lovely form, the abode of all charms, and your countenance with its loving smiles and affectionate looks, a rare sight even for the gods residing in heaven. Whenever, O Lord, with lotus eyes, you depart for Hastinapura or to Mathura to see your friends and relations, every moment that passes without you appears to us as long as a myriad years, and we feel as miserable as eyes without the sun, O Achyuta. Hearing the words uttered by the people, the Lord, who is so fond of his devotees, entered the city, extending his grace to all through his looks. नतास्मते नाथ सदाङ्घ्रिपङ्कजम् विरिञ्चि वैरिञ्च सुरेन्द्रवन्दितम् परायणं क्षेममिहेच्छताम् परम् न यत्र कालः प्रभवेत् परः प्रभुः अवायनस्त्वम् भव विश्वभावन त्वमेव माताथ सुहृत्पतिः पिता त्वं सद्गुरुर्नः परमं च दैवतम् यस्यानुवृत्त्या कृतिनो बभूविम अहो सनाथा भवता स्म यद्वयम् त्रैविष्टपानामपि दूरदर्शनम् प्रेमस्मितस्निग्धनिरीक्षणाननम् पश्येम रूपम् तव सर्वसौभगम् यर्ह्यम्बुजाक्षापससार भो भवान् कुरून्मधून्वाथ सुहृद्दिदृक्षया तत्राब्दकोटिप्रतिमः क्षणो भवेत् रविं विनाक्ष्णोरिव नस्तवाच्युत इति चोदीरिता वाचः
प्रजानां भक्तवत्सलः शृण्वानोऽनुग्रहं दृष्ट्या वितन्वन् प्राविशत्पुरीम्. When we read the meaning and then again go like this for the verse, then try to relate the meaning and pick up those words. So then, with the scripture, you will be attached, and that Sanskrit, small words are there where you can understand that meaning. From that, you should try to. So then, by the time we are finishing few chapters, by reading the verse itself, you will start knowing the meaning. So right now we are taking the help, but later on, before we finish the text, for everyone it will be like you read the Sanskrit and you will get the meaning. But that correlation should be there. That what you have read, that meaning, and then when we are reading the Sanskrit line, bring the meaning for that particular verse. Okay, Radha Krishnan ji. Next five. मधुभोज दशार्हाः कुरुकुर कुकुरान्ध and there is no pause. मधुभोज दशार्हाः कुकुरान्धकवृष्णिभिः. मधुभोजदशार्हाः कुकुरान्तकवृष्णिभिः Perfect. आत्मतुल्यबलैर्गुप्ताम् नागैर्भोगवतीमिव. आत्मतुल्यबलैर्गुप्तां नागैर्भोगवतीमिव प्रण सर्वर्तु सर्वविभव पुण्यवृक्षलताश्रमैः. सर्वर्तु सर्वविभव पुण्यवृक्षलताश्रमैः उद्यानोपवनारामैर्वृतपद्माकरश्रियम्. उद्यानोपवनारामैर्वृतपद्मकरश्रियम् पद्माकर, not पद्माकर. Okay. पद्माकरश्रियम् उद्यानोपवनारामैर्वृतपद्माकरश्रियम्. उद्यानोपवनारामैर्वृतपद्माकरश्रियम्. उद्यानोपवनारामैर्वृतपद्माकरश्रियम् Good. गोपुरद्वारमार्गेषु गोपुरद्वारमार्गेषु कृतकौतुकतोरणाम्. कृतकौतुकतोरणाम् कौतुक कृतकौतुकतोरणाम् चित्रध्वजपताकाग्नैरत् ओके अन्तः चित्रध्वजपताकाग्रैः चित्रध्वजपताकाग्रैः अन्तः प्रतिहतातपाम्. अन्तः प्रतिहतातपाम् सम्मार्जितमहामार्गरथ्यापणकचत्वराम्. सम्मार्जितमहामार्गरत्यापणकचत्वराम् वेरी गुड. सिक्ताङ्गन्धजलैरुक्ताम्. सिक्तां गन्धजलैरुक्ताम् अनुस्वार फलपुष्पाक्षताङ्कुरैः. फलपुष्पाक्षताङ्गुरैः द्वारि गृहाणाञ्च द्वारि च दध्यक्षतफलेक्षुभिः. दध्यक्षतफलेक्षुभिः अलङ्कृतां पूर्णकुम्भैः. अलङ्कृतां पूर्णकुम्भैः महाप्राण बलिभिर्धूपदीपकैः. बलिभिर्धूपदीपकैः
मधुभोजदशार्हार्ह कुगुरान्तकवृष्णिभिः आत्मतुल्यबलैर्गुप्तां नागैर्भोगवतीमिव सर्वतृसर्वा पुण्यवृक्षलताश्रमैः उद्यानोपवनारामैः मृदपद्माकरश्रियम् गोपुरद्वारमार्गेषु कृतकौतुकतोरणाम् चित्रध्वजपताकाग्रैः अन्तः प्रतिहतातपाम् सम्मार्जितमहामार्गरत्यापणकचत्वरां सिक्तां गन्धजलैर्युक्तां फलपुष्पाक्षदाङ्गुरैः द्वारि च दध्यक्षदबलेक्षुभिः अलङ्कृतां पूर्णकुम्भैः दीपकैः Very good. Rajiv, you are okay to read or your throat is still hurting? It's It's hurting. still a problem, so I think Okay, fine. I will read then. No interrupting. That's all. Even as the city of Bhogavati is guarded by the Nagas, the city of Dwaraka was protected by the Madhus, the Bhojas, the Dasharhas, the Arhas, the Kukuras, the Andhakas, and the Vrishnis, branches of the Yadav race, who were their own equals in strength. It was adorned with lotus lakes that were surrounded by orchards, gardens, and parks full of sacred trees and arbors rich in all products of every season. The gates of the city and the palaces, as well as the thoroughfares, were adorned with festoons as a mark of festivity. The city was further decorated with flags and banners of various shapes and designs, the fluttering ends of which intercepted the sun here and there. Its highways, streets, bazaars, and quadrangles had been thoroughly cleaned and sprinkled with scented water and was strewn with fruits, flowers, unbroken rice, what we say, and sprouts. The entrance of every house in the city was adorned with curds, unbroken rice, fruits, and sugarcane, pitchers full of water, offering incense and lights. It's just so nice to visualize. Huh? When Bhagwan is coming and Dwaraka is also very ready to welcome him. And just see all this quadrangular means हम जो चौराहा बोलते हैं ना चौक where the four, it's so just everything in the city is buzzing now with the festive atmosphere. मधुभोजदशार्हार्ह कुकुरान्धकवृष्णिभिः आत्मतुल्यबलैर्गुप्तां नागैर्भोगवतीमिव सर्वर्तु सर्वविभव. This sarvartu, sandhi sarva rutu. All season, whatever is there, everything was there. सर्वर्तु सर्वविभव पुण्यवृक्षलताश्रमैः उद्यानोपवनारामैरुतपद्माकरश्रियम् गोपुरद्वारमार्गेषु कृतकौतुकतोरणा चित्रध्वजपताकाग्रैरन्तः प्रतिहतातपाम् सम्मार्जितमहामार्गरथ्यापणकचत्वराम् Siktang, see this Chatvaram, four roads where it means. Siktang gandha jalairuktam phala pushpakshatankuraihi. Akshata and Ankura. Dwari grihanancha, all the door from all the houses. Dadhyakshata phalekshubihi, the dadhi, akshata phalekshu. Ikshu is that sugar cane. So you read that meaning and then you bring that word into this Sanskrit. So when you correlate that, little bit of Sanskrit will automatically start dawning without learning, going for a proper class. Like how we learn language as a child, we didn't learn any grammar rule. Something is shown red and okay, apple. Then next time you know that word is, that thing is called as apple.
or this is shown red and this is red and other is shown yellow, this is yellow. Then you know that, okay, this is red, this is. We learn language by just like that, by listening. So like this, we will have to learn it only by listening. Then it will come to us without knowing any grammar rule. Grammar will come later. Like we learn grammar only in fifth standard. Until then, we are just simply learning something. Okay. द्वारि द्वारि गृहाणां च दध्यक्षतफलेक्षुभिः अलङ्कृतां पूर्णकुम्भैः बलिभिर्धूपदीपकैः. Okay. So Gigi will be able to chant. It's your turn. Yeah, the throat is quite bad, so I think I'll skip it. I'll skip You my will turn. skip. Okay, Karen. Venkatesh ji. Yes, sir. Okay. So for you, we are going with next 8 verses. It will 23 we will do. Okay, sir. निशम्य प्रेष्ठमायान्तम् निशम्य प्रेष्ठमायान्तम् वसुदेवो महामनाः वसुदेवो महामनाः अक्रूरश्चोग्रसेनश्च अक्रूरश्चोग्रसेनश्च रामश्चाद्भुतविक्रमः रामश्चाद्भुतविक्रमः प्रद्युम्नश्चारुदेष्णश्च प्रद्युम्नश्चारुतेर्णश्च देष्णश्च साम्बोजाम्बवती सुतः साम्बोजाम्बवती सुतः प्रहर्षवेगोच्छ्षित प्रहर्षवेगोच्छ प्रहर्षवेगोच्छ्षित शयनासन भोजनाः प्रहर्षवेगोश्चषित शयनासन भोजनाः वारणेन्द्रं पुरस्कृत्य वारणेन्द्रं पुरस्कृत्य ब्राह्मणैः ससुमङ्गलैः ब्राह्मणैः ससुमङ्गलैः शङ्खतूर्यनिनादेन शङ्खतूर्णनिनादेन पूर्ण no तूर्य not तूर्ण शङ्खतूर्यनिनादेन ब्रह्मघोषेण चादृताः ब्रह्मघोषेण चादृताः प्रत्युज्जग्मूरथैर्हृष्टाः प्रत्युज्जग्मुरथैर्हर्ष्टाः महाप्राण प्रणयागतसाध्वसाः प्रणयागतसाध्वसाः वारमुख्याश्च शतशः वारमुख्याश्च शतशः यानैस्तद्दर्शनोत्सुकाः यानैस्तद्दर्शनोत्सुकाः लसत्कुण्डलनिर्भातकपोलवदनश्रियः कपोलवदनश्रियः नटनर्तकगन्धर्वाः नटनर्तकगन्धर्वाः सूतमागधवन्दिनः सूतमागधवन्दिनः गायन्ति चोत्तमश्लोकचरितान्यद्भुतानि च गायन्ति चोत्तमश्लोकचरितान्यद्भुतानि च भगवांस्तत्र बन्धूनाम् भगवांस्तत्र बन्धूना
पौराणामनुवर्तिनाम् पौराणामनुवर्तिनाम् यथा विद्युपसङ्गम्य यथा विद्युपसङ्गम्य विद्युद्यु शार्ट् सर्वेषां मानमादधे सर्वेषां मानमादधे प्रह्वाभिवादनाश्लेषकरस्पर्शस्मिते क्षणैः प्रह्या प्रह्वा प्रह्या it is प्रह्वाभिवादनाश्लेषकरस्पर्शस्मिते क्षणैः प्रह्वाभिवादनाश्लेषकरस्पर्शास्मिते क्षणैः आश्वास्य चाश्वपाकेभ्यः श्वास्य चाश्वपाकेभ्यः वरैश्चाभिमतैर्विभुः वरैश्चाभिमतैर्विभुः स्वयं च गुरुभिर्विप्रैः स्वयं च स्वयं च गुरुभिर्विप्रैः रुषाट् सदारैस्थविरैरपि सदा रैस्तविरैरपि आशीर्भिर्युज्यमानोऽन्यैः आशी आशीर् भिर् आशीर्भियुज्यमानो आशीर्भिर् आशीर्भिर् He's long आशीर्भिर्युज्यमानो आशीर्भिर्युज्यमानोऽन्यैः आशीर्भिर्युज्यमानोर्नैः वन्दिभिश्चाविशत्पुरम् वन्दिभिश्चावीक्षत्पुरम् Do the whole thing. निशम्य मायान्तं वसुदेवो महामनाः अक्रूरश्चोग्रसेनश्च रामश्चाद्भुतविक्रमः प्रद्युम्र प्रद्युम्रश्चारुणे प्रद्युम्नश्चारुदेष्णश्च प्रद्युम्नश्चारुदेष्णश्च साम्भोजाम्बवती सुतः प्रहर्षवेगोच्छ्वसित शयनासन भोजनाः वारणेन्द्रं पुरस्कृत्य ब्राह्मणैः ससुमङ्गलैः शङ्खतूर्यनिनादेन ब्रह्मघोषेण चादृताः प्रत्युज्य प्रत्युज्य प्रत्युज्यमूर्धैर्हृष्टाः प्रणयागत साध्वसाः वारमुख्याश्च शतशो ततशः यान् वारमुख्याश्च शतशः यानैस्तदर्शनोत्सुकाः लसत्कुण्डलनिर्भात वदनश्रियः नटनर्तकगन्धर्वाः सूतमागधवन्तिनः गायन्ति चोत्तमश्लोकाः
उत्तमश्लोक चरितान्यत् भूतानि च भगवांस्तत्र बन्धूनां पौराणामनुवर्तिनां यथा विद्युपसङ्गम्य सर्वेषामानमादधे प्रह्वाभिवादनाश्लेष करस्पर्शस् परस्म one minute. स्मितेक्षणैः परस्पर्श करस्पर्शस्मिते क्षणैः आश्वास्य चाश्वपाकेभ्यो पाकेभ्यः वरेश्चाभिमतैर् आश्वास्य चाश्वपाकेभ्यः आश्वास्य चाश्वपाकेभ्यः वरेश्चाभिमतैर्विभुः स्वयं च गुरुभिर्विप्रैः सादरैस्तविरैरपि आशीभिर्युज्यमानोन् आशीभिर्युज्यमानो नै आशीभिर्युज्यमानोन् यैः वन्दिभिश्चाविशत् वन्दिभिश्चाविशत्पुरम्. The noble-minded Vasudev and Akrura and King Ugrasena and Sri Ram of marvelous prowess and Pradyumna and Charudeshna and Samba, Jambavati's son, in transport of joy, quitted their beds and seats and even meals on hearing the return of the most beloved Sri Krishna. Excited with emotion and full of joy and esteem, they placed the lordly elephant at their head and accompanied with Brahmanas reciting benedictory hymns and equipped with articles of good omen, they mounted their chariots and sallied forth to meet Lord amidst the blast of conch and trumpets and chanting the Vedic hymns. The chief among the courtesans, whose faces looked very charming, with their cheeks radiated by splendid earrings, proceeded in their hundreds in palanquins, eager to have a look at him. Even so, actors, dancers, songsters, as well as panegyrists, bards, minstrels glorified wonderful exploits of the Lord of excellent renown. The Lord on that occasion met his kinsmen and attendants as well as the citizens in the appropriate manner and showed his consideration to all, gratifying them all down to the paraya by bowing down his head, greeting in respectful terms, clasping to the bosom, pressing the hand of and greeting with smiles and endearing looks, and granting them boons of their choice, and himself blessed by his elders, the Brahmanas and their wives, the aged folk and others, including the panegyrists, and Almighty Lord entered the city. निशम्य प्रेष्ठमायान्तम् वसुदेवो महामनाः अक्रूरश्चोग्रसेनश्च रामश्चाद्भुतविक्रमः. Over here, Ram means Balram. प्रद्युम्नश्चारुदेष्णश्च साम्बो जाम्बवती सुतः प्रहर्षवेगोच्छ्वसितशयनासनभोजनाः वारणेन्द्रपुरस्कृत्य ब्राह्मणैः स सुमङ्गलैः शङ्खतूर्यनिनादेन ब्रह्मघोषेण चाधृताः प्रत्युज्जग्मुरथैर्हृष्टाः प्रणयागतसाध्वसाः वारमुख्याश्च शतशः ध्यानैस्तद्दर्शनोत्सुकाः लसत्कुण्डलनिर्भातकपोलवदनश्रियः
नटनर्तकगन्धर्वाः सूतमागधवन्दिनः गायन्ति चोत्तमश्लोकचरितान्यद्भुतानि च भगवांस्तत्र बन्धूनां पौराणामनुवर्तिनां यथा विद्युपसङ्गम्य सर्वेषां मानमादधे प्रह्वाभिवादनाश्लेषकरस्पर्श स्मिते क्षणैः आश्वास्य चाश्वपाकेभ्यः वरैश्चाभिमतैर्विभुः स्वयं च गुरुभिर्विप्रैः सदारैः स्थविरैरपि आशीर्भिर्युज्यमानोऽन्यैः वन्दिभिश्चाभिषत्पुरम् विद्यार्थी We'll do for you till 30. राजमार्गं गते कृष्णे राजमार्गं गते कृष्णे द्वारकायाः कुलस्त्रियः कुलस्त्रियः हर्म्याण्यारुरुहुर्विप्र विप्र तदीक्षणमहोत्सवाः तदीक्षणमहोत्सवाः नित्यन्निरीक्षमाणानान् यदपि द्वारकौकसाम् न वितृप्यन्ति हि दृशः श्रियो धामाङ्गमच्युतम् श्रियो निवासो यस्योरः श्रियो निवासो यस्योरः पानपात्रं मुखं दृशाम् मुखं अनुस्वारात्मकार बाहवो लोकपालानां सारंगाणां पदाम्बुजम् सितातपत्रव्यजनैरुपस्कृतः प्रसूनवर्षैरभिवर्षितः पथि पिशङ्गवासा वनमालया बभौ खनो यथार्कोडुपचापवैद्युतैः You do this much, then we read further. Yeah. राजमार्गं गते कृष्णे द्वारकायाः कुलस्त्रियः हर्म्याण्यारुरुहुर्विप्र तदीक्षणमहोत्सवाः नित्यं निरीक्षमाणानां यदपि द्वारकौकसां न वितृप्यन्ति हीदृशः श्रियो धामाङ्गमच्युतम् श्रियो निवासो यस्योरः पानपात्रं मुखं दृशाम् श्रियो निवासो यस्योरः पानपात्रं मुखं दृशाम् बाहवो लोकपालानां बाहवो लोकपालानां सारंगाणां पदाम्बुजम् सितातपत्रव्यजनैरुपस्कृतः
You have to say it quickly, not Rupaskritah. Sitatapatra-vyajanairupaskritaः. सितातपत्रव्यजनैरूपस्कृतः प्रसूनवर्षैरभिवर्षितः पथि विषङ्गवासा वनमालया बभौ घनो यथार्कोडुपचापवैद्युतैः. When short sounds come, no? Harmyanya, ruruhur. But so when you pause, ruruhur, then you're making it dirgha. Tadikshana, dikshana, you have to pause. But tadikshana, if you do, it is becoming short. Nitya niriksha, it is dirgha. So dirgha is becoming rasva and rasvas are becoming dirgha. We'll do that reading. We'll go for the next three. Pravishtastu gruham pitroho. प्रविष्टस्तु गृहं पित्रोः परिष्वक्तस्वमातृभिः परिष्वक्तस्वमातृभिः ववन्दे शिरसा सप्त ववन्दे शिरसा सप्त देवकी प्रमुखा मुदा देवकी प्रमुखा मुदा ताः पुत्रमङ्गमारोप्य ता पुत्रमङ्गमारोप्य विसर्ग ताः पुत्र ताः पुत्रमङ्गमारोप्य स्नेहस्रुतपयोधराः स्नेहस्नुतपयोधराः हर्षविह्वलितात्मानः हर्षविह्वलितात्मानः शिशिचुर्नेत्रजैर्जलैः शिशिचुर्नेत्रजैर्जलैः अथाविशत्स्वभवनम् अथाविशत्स्वभवनम् सर्वकाममनुत्तमम् सर्वकाममनुत्तमम् आसादायत्र पत्नीनाम् प्रासादायत्र पत्नीनाम् सहस्राणि च षोडश सहस्राणि च षोडश पत्न्यः पतिं प्रोष्य गृहानुपागतम् पत्न्यः पतिं प्रोष्य गृहानुपागतम् विलोक्य सञ्जातमनो महोत्सवाः विलोक्य सञ्जातमनो महोत्सवाः उत्तस्थुरारात् सहसा स्वनाशयात् उत्तस्थुरारात् सहसा सनाशयात् साकं व्रतैर्व्रीडितलोचनाननाः साकं व्रतैर्वीडितलोचनाननाः पिशङ्गवासा वनमालया बभौ प्रविष्टस्तु प्रविष्टस्तु गृहं पित्रो प्रविष्टस्तु गृहं पित्रोः प्रविष्वक्तः स्वमातृभिः ववन्दे शिरसा सप्त देवकी प्रमुखा मुदा ताः पुत्रमङ्कमारोप्य स्नेहस्नुतपयोधराः हर्षविह्वलितात्मानः नेत्रजलैर्जलैः No, not नेत्रजलैर्जलैर् नेत्रजैर्जलैः अथाविशत् स्वभवनम् सर्वकाममनुत्तमम् प्रासादायत्र पत्नीनां सहस्राणि च षोडश पत्न्यः पतिं प्रोष्य गृहानुपागतम् विलोक्य सञ्जातमनो महोत्सवाः उत्तस्थुरारात् सहसा सनाशयात् साकं
वीडितलोचनाननाः. Good. Thank you. Lataji. तमात्मजै दृष्टिभिरनन्तरात्मना तमात्मजै दृष्टिभिरनन्तरात्मना तमात्मजैर्दृष्टिभिरन्तरात्मना दुरन्तभावाः परिरेभिरेपतिम् दुरन्तभावाः परिरेभिरेपतिम् निरुद्धमप्यास्रवदम्बुनेत्रयोः निरुद्धमप्यास्रवदम्बुनेत्रयोः विलज्जतीनां भृगुवर्यवैक्लवात् विलज्जतीनां भृगुवर्यवैक्लवात् यद्यप्यसौ पार्श्वगतो रहो गतः यद्यप्यसौ पार्श्वगतो रहो गतः तथापि तस्याङ्घ्रियुगन्नवन्नवम् तथापि तस्याङ्घ्रियुगन्नवन्नवम् पदे पदे काविरमेतत् पदे पदे काविरमेत तत्पदात् एंडिंग पदे पदे काविरमेत तत्पदात् चलापि यच्छ्रीर्न जहाति कर्हिचित् चलापि यच्छ्रीर्न जहाति कर्हिचित् एवं नृपाणां क्षितिभारजन्मनाम् एवं नृपाणां क्षितिभारजन्मनाम् अक्षौहिणीभिः परिवृत्ततेजसाम् अक्षौहिणीभिः परिवृत्ततेजसाम् विधाय वैरं श्वसनो यथानलम् विधाय वैरं श्वसनो यथानलम् मिथो वधेनो परतो निरायुधः मिथो वधेनो परतो निरायुधः स एष नरलोकेऽस्मिन् न एष नरलोकेऽस्मिन् अवतीर्णः स्वमायया. But this double na, isn't it? Yeah, but that we have done, no, that sandhi, namudagama sandhi. So avatirna, it is with the sandhi, double na has come. Okay. I'll just make a note here. Sa esha naralokesmin avatirna swamayaya. रेमे स्त्रीरत्नकूटस्थः रेमे स्त्रीरत्नकूटस्थः भगवान् प्राकृतो यथा भगवान् प्राकृतो यथा. Okay, so do till here. It's I think we need to also say the meaning of the previous 5. Wait a minute, be patient. From Atmajair, because the time is, we have to first finish chanting. तमात्मजैर्दृष्टिभिरन्तरात्मना दुरन्तभावाः परिरेभिरेपतिम् निरुद्धमप्यास्रवदम्बुनेत्रयोः विलज्जतीनां भृगुवर्यवैक्लवात् यद्यप्यसौ पार्श्वगतो रहो गतः तथापि तस्याङ्घ्रियुगन्नवन्नवम् पदे पदे काविरमेत तत्पदात् चलापि यच्छ्रीर्न जहाति कर्हिचित् एवं नृपाणां क्षितिभारजन्मनाम् अक्षौहिणीभिः परिवृत्ततेजसाम् विधाय वैरं श्वसनो यथानलम् मिथो वधेनो परतो निरायुधः स एष नरलोकेऽस्मिन् अवतीर्णः स्वमायया रेमे स्त्रीरत्नकूटस्थः भगवान् प्राकृतो यथा. Shobhaji,
We'll just complete that off. उद्दाम भाव पिशुनामलवल्गुहास व्रीडावलोक निहतो मदनोऽपि यासाम् उद्दाम भाव पिशुनामलवल्गुहास व्रीडावलोक निहतो. Okay. उद्दाम भाव पिशुनामलवल्गुहास व्रीडावलोक निहतो मदनोऽपि यासाम्. Excellent. सम्मुह्य चापमजहात् प्रमदोत्तमस्ता. सम्मुह्य चापमजहात् प्रमदोत्तमास्ता. यस्येन्द्रियं विमथितुं कुहकैर्न शेकुः. यस्येन्द्रियं विमथितुं कुहकैर्न शेकुः. Perfect. तमयं मन्यते लोकः. तमयं मन्यते लोकः. यसङ्गमपि सङ्गिनम्. ह्यसङ्गमपि सङ्गिनम्. आत्मौपम्येन मनुजम्. आत्मौपम्येन मनुजम्. व्यापृण्वानं यतो बुधः. व्यापृण्वानं यतो बुधः. एतदीशनमीशस्य प्रकृतिस्थोऽपि तद्गुणैः. न युज्यते सदात्मस्थैः. न युज्यते सदात्मस्थैः. यथा बुद्धिस्तदाश्रया. यथा बुद्धिस्तदाश्रया. तम्मे निरे बलामूढाः. तम्मे निरे बलामूढाः. त्रैणं चानुव्रतं रहः. स्त्रैणं चानुव्रतं रहः. अप्रमाणविदो भर्तुः. अप्रमाणविदो भर्तुः. ईश्वरं मतयो यथा. ईश्वरं मतयो यथा. ॐ तत्सत् इति श्रीमद्भागवते महापुराणे. ॐ तत्सत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्याने श्रीकृष्णद्वारका प्रवेशो नामैकादशोऽध्यायः. हरि ओम् तत्सत्. श्रीकृष्णद्वारका प्रवेशे प्रवेशो श्रीकृष्णद्वारका प्रवेशो नामैकादशोऽध्यायः. हरि ओम् तत्सत्. Now you can start from 56. Uddama Bhava. उद्धाम भाव उद्दाम भाव वल्गुहास व्रीडावलोक निहतो मदनोऽपि यासाम्. सम्मुह्य चापमजहात् प्रमदोत्तमास्ता. यस्येन्द्रियं
विमथितुन् कुहकैर्नश्येकुः तमयं मन्यते लोकः ह्यसङ्गमपि सङ्गिनम् आत्मौपम्येन मनुजं व्यापृण्वानयतो बुधः एतदीशनमीशस्य प्रकृतिस्थोऽपि तद्गुणैः न युज्यते सदात्मस्थैः यथा बुद्धिस्तदाश्रया तं मे निरे बलामूढाः स्त्रैणं चानुव्रतो रहः अप्रमाणविदो भर्तुः ईश्वरं मतयो यथा ॐ तत्सत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्याने श्रीकृष्णद्वारकाप्रवेशो नामैकादशोऽध्यायः हरि ओम तत्सत्. Very sweet. So now we will quickly read the meaning from verse 24 onwards. As Shri Krishna was passing along the main road, the women of respectful families of Dwaraka went up to the top of their mansions, O Shaunaka, to enjoy the grand feast of his sight. The bosom of Lord Achyuta is the abode of Shri. His countenance, a cup of nectar for all eyes to drink from. His arms, the habitat of the guardians of the different worlds. His lotus-like feet, the home of the bee-like devotees. Nay, each of his limbs is an embodiment of elegance. That is why the eyes of the residents of Dwaraka knew no satiety, even though they beheld him every day. With the white umbrella spread over his head, and pair of chauris waving on both sides, and flowers raining all around the Lord, who was clad in yellow robes and adorned with his garland of silver flowers, shone on the road like a cloud with the sun shining overhead. A pair of moons moving in circle about it, stars scattered all around, and a rainbow and flashes of lightning illumining it. Wow. Description of the Lord. Just mark it, read it, and then go back to that Sanskrit to enjoy that. That's when a Bhagavat is Rasamalayam, they say. First of all, he entered the palace of his parents and gladly bowed his head to all his 7 mothers, Devaki and others, who in their turn clasped him to their bosom. As they placed their son in their lap, milk flowed from their breasts due to their affection for him, and beside themselves with joy, they bathed him in tears. He next entered his own palace, unsurpassed by any other, which was equipped with all that could be desired, and had separate mansion for each of his consorts, 16,000 and odd in number. The ladies felt overjoyed at heart to behold from a distance their lord, who had returned home after a long absence, and with bashful eyes and faces, they quickly abandoned their seats as well as their thought of him, as also the vows of austerity. Full of infinite love, they embraced their Lord first mentally, then by their sight, and lastly by their body as well as through their babes. Under the pretext of offering the babies of his embrace or in the person of the babes themselves, according to the maxim that it is the father himself who is born in the shape of his son. Atma vai jayate putraha. The tears which they had so far kept within the corners of their eyes, out of their bashful nature, now trickled down in spite of themselves, O Shaunaka, since they could no longer control their emotion. Although he remained by their side, and that too in their private chamber, his feet appeared to them as full of fresher charm every moment. What woman could cease to love those feet, which even Shri cannot abandon even for a moment, though noted for her fickleness? Even as the wind burns a whole thicket of bamboos by producing fire,
so did Krishna work the mutual destruction of princes who had proved a burden to the earth since their very birth and grown very powerful in the meantime, by pitting one against another, and in a like manner brought about the extermination of their hosts as well, himself adhering to his vow of not taking up arms, and he became silent. It was the same Lord who, having appeared in the mortal world in his own playful way, sported in the midst of thousands of most charming women like a worldly man. Stung by the guileless and winsome smiles and bashful looks that bespoke their profound love, even Cupid fainted and dropped his bow. These jewels among women, however, could not disturb the serenity of his mind by their amorous gestures. Finding him actively engaged like themselves, the people, ignorant as they are, look upon him who is absolutely unattached as a human being full of attachment. Herein lies the divinity of the Almighty Lord, that even though abiding in Prakriti, he never gets tainted by the gunas of Prakriti, just as mind that has taken refuge in him is never contaminated by the gunas of Prakriti abiding in it. Nay, those ignorant ladies themselves, little knowing his greatness, looked upon him as a henpecked husband devoted to their service in their private chamber, even as the notions of aham conceive of God as sharing their own characteristics. We are gone super late, but I'll try to chant it off quickly. We are 5 minutes late for the daily Gita, which is already almost closer to 11 in Singapore. But we'll quickly chant and complete. राजमार्गङ्गते कृष्णे द्वारकायाः कुलस्त्रियः हर्माण्यारुरुः विप्रतदीक्षणमहोत्सवाः नित्यनिरीक्षमाणानां यदपि द्वारकौकसा न वितृप्यन्ति हि दृशः श्रियो धामाङ्गमच्युतम् श्रियो निवासो यस्योरः पानपात्रमुखं दृशा बाहवो लोकपालानां सारङ्गाणां पदाम्बुजम् सितातपत्रव्यजनैरुपस्कृतः प्रसूनवर्षैरभिवर्षितः पथि विषङ्गवासावनमालया बभौ घनो यथार्कोडुपचापवैद्युतैः प्रविष्टस्तु गृहं पित्रोः परिष्वक्तस्व मातृभिः ववन्दे शिरसा सप्त देवकी प्रमुखा मुदा ताः पुत्रमङ्कमारोप्य स्नेहसृतपयोधराः हर्षविह्वलितात्मानः शिशुचुर्नेत्रजैर्जलैः अथा विशत्स्व भवनं सर्वकाममनुत्तमं प्रासादायत्र पत्नीनां सहस्राणि च षोडश पत्न्यः पतिं प्रोष्य गृहानुपागतं विलोक्य सञ्जातमनो महोत्सवाः उत्प्रस्थुरारात् सहसा सनाशयात् साकं व्रतैर्व्रीडितलोचनाननाः तमात्मजैर्दृष्टिभिरन्तरात्मना दुरन्तभावाः परिरेधिरे पतिं निरुद्धमप्यास्रवदम्बुनेत्रयोः विलज्जितानां भृगुवर्यवैक्लवात् यद्यप्यसौ पार्श्वगतो रहो गतः तथापि तस्याङ्घ्रियुगन्नवन्नवम् पदे पदे काविरमेत तत्पदात् चलापि यच्छ्रीर्न जहाति कर्हिचित् एवं नृपाणां क्षितिभारजन्मनाम् अक्षौहिणीभिः परिवृत्त तेजसां विधाय वैरं श्वसनो यथानलं मिथो वधेनोपरतो निरायुधः स एष नरलोकेऽस्मिन् अवतीर्णः स्वमायया रेमे स्त्रीरत्नकूटस्थः भगवान् प्राकृतो यथा उद्दामभावपिशुनामलवल्गुहा सव्रीडावलोकनिहतो मदनोऽपि यासाम् सम्मुह्य चापमजहात् प्रमोदोत्तमास्त यस्येन्द्रियं विमथितुं कुहकैर्न शेकुः तमयं मन्यते लोकः ह्य सङ्गमपि सङ्गिनम् आत्मौपम्येन मनुजं व्यापृण्वानं यत्तो बुधः एतदीशनमीशस्य प्रकृतिस्थोऽपि तद्गुणैः न युज्यते सदात्मस्थैः यथा बुद्धिस्तदाश्रया तं मे निरेबला मूढाः स्त्रैणं चानुव्रतौ रहः प्रमाणविदो भर्तुः ईश्वरं मतयो यथा ॐ तत्सत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्याने श्रीकृष्णद्वारकाप्रवेशो नामैकादशोऽध्यायः।
Hari Om Tat Sat. Sada Sarvatra Govinda Nama Sankirtanam. Govinda Govinda Narayana Akhila Guru Bhagavan Namaste. It is immense krupa. Somehow we have completed, borrowing so much time from Daily Gita. And today Daily Gita has 10th and 11th chapter. So it's a long thing. But if you have any doubts, keep it for now. We will take it up in the next session. Next session also we are going to complete the 12th. Come with that Sankalpa. Probably reread. And this chapter, read Lord's description again and enjoy that rasa. We'll quickly end enjoying the Daily Gita. And hold your questions. You can ask. I'll open the group of Bhagavad. If you have any questions, you can put over there. I'll open it for a poll also. A thought is coming just now only that if we want to take a class on Thursday additional, if it's possible. I don't know, just a thought that flashed when I was reading fast. Om Purnamadav Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnameva Vashishyate Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om Shri Krishnarpanamastu. Hari Om, everyone. Thank you for holding on, even it's so late. Thank you. Thank you, Varsha. Thank you. Thank you. Thank you so much. Thank you Thank you, so much. Jay. Thank you. Shubharatri. Shubharatri ji. Join for Daily Gita.